श्री स्वामीनाथ षट्क स्तोत्रम रागम रेवती। हे स्वामीनाथ बंधो भस्मलिप्तांग कांगेय कारुण्य सिंधु रुद्राक्षदारिन् नमस्ते रौद्ररोगं हरत्वं पुरारेर्कुरु मे राकेन्दुवक्त्रं भवन्तं माररूपं कुमारं भजे कामपूरम् मां भागिरोगादघोरात् मङ्गलभागवादेन पङ्गात् स्वराणां कालाच्च दुष्पापकूलात् कालस्य सूनुं भजे क्रान्तसानुं ब्रह्मादयो यस्य शिष्याः ब्रह्मपुत्रा किरौ यस्य सोबानभूताः सैन्यं सुराश्चापि सर्वे सामवेदादिकेयं भजे कार्तिकेयं काषाय संविदगात्रं कामरोगातिसंहारि भिक्षान्नपात्रम् कारुण्यसम्पूर्णनेत्रं शक्तिहस्तं पवित्रं भजे शम्भु पुत्रम् श्रीस्वामी शैले वसन्तं साधु संगस्य रोगान् सदा संहरन्तम् ओंकार तत्त्वं वदन्तौ शम्भुकर्णे हसन्तं भजे हंसि सन्तौ। श्री सुब्रह्मण्य स्वामी तिरुवडिगळे शरणं शरणं शरणम्।